सर्वेषां स्वागतं। मम नामः पापिया साहा। अहं कालना महाविद्यालये शिक्षण विभागस्य एको प्रशिक्षणार्थी। अहम् अधुना ई-कण्टेण्ट् माध्यमेन संस्कृत पठिष्यामि। श्रेणिः अष्टमी। अद्यतन पाठः पिपासार्थ वायसः कथा। एकस्मिन् वने एकः काकः निवसति। निवसति शब्दस्य प्रकृतिप्रत्यय निपूर्वकः वस् धातो लट्-ति। एकदा ग्रीष्मकाले स पिपासया आकुलो भवति। स इति पदेन काकः अर्थात् वायसः बोध्यन्ते। भवति प्रकृतिप्रत्ययः भू धातो लट्-ति। स जलाय इतस्ततः भ्रमति। स इति शब्देन वायसः अर्थात् काकः बोध्यते। इतस्ततः शब्दस्य सन्धिविच्छेदं इतः जोग् ततः। भ्रमति शब्दस्य प्रकृतिप्रत्ययः भ्रम धातो लट्-ति। सहसा एकस्मिन् स्थाने स एकं घटं दृष्ट्वा उल्लसितः अभवत्। सहसा एकस्मिन् स्थाने स एकं घटं दृष्ट्वा आनन्दितः अभवत्। कलशमध्ये तु तस्य चञ्चुपुटं न प्रविष्टम्। चञ्चुपुटं शब्दस्य अर्थः चञ्चुस्य अग्रभागः। तत्र तु सलिलम् अधः स्थितम्। अहम् अस्मात् कलशात् जलं पास्यामेव इति मनसि विचिन्त्य कलशस्य पातनाय बहुधा यत्नपर अभवत्। पास्यामि जोग् एवः पास्यामेव। यत्नपर अभवत् शब्दस्य सन्धिविच्छेदं यत्नपर जोग् अभवत्। परं कलशस्य गुरुत्वात् तस्य प्रयासः विफलः अभवत्। तदा स उपायं चिन्तयति। अथ क्षणं चिन्तयित्वा दूरतः उपलखण्डान् एकम् एकं कृत्वा अवहत्। कलशमध्ये अक्षिपत् च। उपलखण्डान् शब्दस्य अर्थः प्रस्तरखण्डः। ततः क्रमेण जलं कलशमुखे समुपस्थितम्। तदा वायसः स्वेच्छया जलं पीत्वा परितृप्तः बभूव। पीत्वा शब्दस्य प्रकृतिप्रत्ययः पा धातो त्वाच् प्रत्ययः। बभूव इति शब्दस्य प्रकृतिप्रत्ययः भू धातो लिट् अ। स काकः चतुरः। स शब्देन वायसः बोध्यते। चतुर शब्दस्य अर्थः चालाक्। स निजेन उद्यमेन सफलः भवति। भवति इति शब्दस्य प्रकृतिप्रत्ययः भू धातो लट्-ति। अतः हि साधना उच्यते उद्यमेन हि सिद्ध्यति कार्यम्। सर्वेषां धन्यवादः।